सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉ गणेश हेगडे। अथ वार्ताः। प्रधानमन्त्री श्री नरेन्द्र मोदी वैश्विकहिताय कृतकबुद्धिमत्तायाः विकासं कर्तुम् आग्रहं कृतवान्। नवदिल्ल्यां भारतमण्डपे अनेकेषां विश्वनेतॄणाम् उपस्थितौ ऐषमः भारत AI इम्पैक्ट शिखरसम्मेलनस्य उद्घाटनं कुर्वन् प्रधानमन्त्री मोदी उक्तवान् यत् AI इत्यस्मिन् भारतम् अवसरान् भविष्यस्य प्रारूपं च पश्यति। सः कृतकबुद्धिमत्तायाः लोकतान्त्रिकीकरणे बलं दत्तवान् यदेतत् विशेषतः वैश्विकदक्षिणस्य कृते समावेशस्य सशक्तीकरणस्य च साधनं भवितुमर्हति। श्रीमोदी अवदत् यत् विश्वं तस्मिन् युगे प्रविशति यत्र मानवः बुद्धिमत्ता प्रणाली च मिलित्वा सह निर्माणं सहकार्यं सह विकासं च कुरुतः। सः अवदत् यत् AI इतीदं कार्यम् अभिनवम् अधिकं कार्यक्षमम् अधिकं प्रभावशालिनं च करिष्यति। प्रधानमन्त्रिणा प्रोक्तं यत् भारतं न केवलं नूतनप्रौद्योगिक्याः विकासं करोति अपितु तीव्रगत्या प्रौद्योगिक्याः स्वीकारमपि करोति। ये समिट जिस भारत में हो रही है वो भारत 1/6 ऑफ ह्यूमैनिटी को रिप्रेजेंट करता है। भारत दुनिया की सबसे बड़ी युवा आबादी का देश है, सबसे बड़े टेक टैलेंट पूल का केंद्र है, सबसे बड़े टेक एनेबल्ड इकोसिस्टम का उदाहरण है। भारत नई टेक्नोलॉजी बनाता भी है और उसे अभूतपूर्व तेजी से अपनाता भी है। इस समिट का भारत में होना भारत के साथ ही पूरे ग्लोबल साउथ के लिए गर्व का विषय है। प्रधानमंत्री नरेंद्र मोदी नवदिल्ल्यां इंडिया AI इम्पैक्ट इति भारत कृतकबुद्धिमत्ता का प्रभाव शिखर सम्मेलने व्यापारिक नेतृभिः सह गोलोत्पीठिका चर्चासभायाः अध्यक्षताम् अकरोत्। सामाजिक माध्यमसन्देशे श्रीमोदिना प्रोक्तं यत् अस्मिन् सम्मेलने AI इत्यस्य प्रौद्योगिक्याः नवीनतायाः च जगतः विविधहितधारकाः एकत्र समागताः। उपराष्ट्रपतिः CP राधाकृष्णन्वर्यः ह्यः नवदिल्ल्याम् ओपन AI इत्यस्य प्रमुखेन जॉर्ज ओसबोर्न इत्यनेन ओपन AI इत्यस्य मुख्य वैश्विककार्याणाम् अधिकारिणा क्रिस लेहाने इत्यनेन अथ ओपन AI इत्यस्य रणनीतिक वैश्विककार्याणां भारतप्रमुखया प्रज्ञा मिश्रा इत्यनया सह मिलितवान्। अन्तर्जालीय माध्यमसन्देशे उपराष्ट्रपतिः अवदत् यत् अस्मिन् मेलनावसरे आर्टिफिशियल् इंटेलिजेंस इत्यस्य उदयमानविकासानां तस्य अनुप्रयोगानां भारतस्य AI परिदृश्यस्य द्रुतविस्तारस्य च विषये चर्चाः अभवन्। अद्य केन्द्रीय नागरिक उड्डयन मन्त्री राममोहन नायडुः, राज्यमन्त्री मुरलीधर मोहलः, सूचना प्रसारण राज्यमन्त्री डॉ एल मुरुगनः संयुक्तरूपेण कोयम्बटूर विमानस्थानके उड़ान यात्री कैफे इत्यस्य अथ अन्यसुविधानाम् उद्घाटनं करिष्यति। विमानस्थानकस्य निदेशकः मोहम्मद आरिफः ह्यः वार्ताहरसमूहान् अवदत् यत् विमानस्थानकात् प्रतिदिनं 28तः 30 विमानसेवाः प्रचलन्ति, यत्र विमानयानसेवा सिंगापुर, शारजा इत्यादि अन्यदेशानां कृतेऽपि वर्तन्ते। केन्द्रीय गृहमन्त्री अमित शाहः असम राज्यस्य काचरमण्डले वाइब्रेंट विलेजेस इत्यस्य द्वितीय कार्यक्रमस्य शुभारम्भं करिष्यति। कार्यक्रमस्य उद्देश्यं सीमाग्रामेषु परिष्कारः, स्थायी जीविकायाः अवसराणां निर्माणं, विकसित भारतस्य दृष्ट्या सुरक्षित सीमा समुदायस्य पोषणं च वर्तते। वाणिज्य उद्योगमन्त्री पीयूष गोयलः उक्तवान् यत् भारतं वैश्विक खाद्यसुरक्षायाः सशक्त विश्वसनीय स्तम्भरूपेण विकसति। अन्तर्जालीय सन्देशे श्रीगोयलेन उक्तं यत् हरियाणा राज्येन कृषि संसाधित खाद्य उत्पाद निर्यात विकास प्राधिकरणस्य माध्यमेन मडगास्कर इत्यत्र 7,000 मेट्रिक टन मितं पोषणयुक्त तण्डुलानां निर्यातं कृतमस्ति। सः अवदत् यत् एषा उपलब्धिः भारतस्य पोषणक्षमतायाः प्रौद्योगिकी बलस्य च स्पष्ट साक्ष्यं वर्तते। अद्य श्रीलंका देशस्य पल्लेकेले अन्ताराष्ट्रिय क्रिकेट क्रीडाङ्गणे 20-20 अन्ताराष्ट्रिय क्रिकेट क्रीडायाम् अन्तिमे समूह B संघर्षे ऑस्ट्रेलिया देशः ओमान देशं सम्मुखीकरिष्यति इति वार्ताः।